தொண்டை அப்படி இருந்தோ தெரியாது, ட்ரை பண்ணுறேன். அஸ்மத் குருப்யோ நமः, அஸ்மத் பரமகுருப்யோ நமः, அஸ்மத் சர்வகுருப்யோ நமः. ஸ்ரீமதே ராமானுஜாய நமः. அஸ்மத் குரு பரம்பராயை நமோ நமः. श्रीमद् गीता भाष्य तात्पर्य चंद्रिकायां द्वितीयाध्यायः. तत्र अष्टमः श्लोकः तद्भाष्यञ्च. संजय उवाच एवमुक्त्वा हृषीकेशं गुडाकेशः परन्तपः नयोत्स्य इति. अष्टमनवमश्लोकौ. एवमस्थाने समुपस्थितस्नेहकारुण्याभ्याम् अप्रकृतिं क्षत्रियाणां युद्धं परमधर्ममपि अधर्मं मन्वानं धर्मबुभुत्सया च शरणागतं पार्थम् उद्दिश्य आत्मयाथात्म्यज्ञानेन युद्धस्य फलाभिरंसन्धिरहितस्य आत्मप्राप्त्युपायता ज्ञानेन च विना अस्य मोहो न शाम्यतीति मत्वा भगवता परमपुरुषेण अध्यात्मशास्त्रावतरणं कृतं तदुक्तम् अस्थानस्नेहकारुण्यधर्माधर्मधिया कुलं पार्थं प्रपन्नमुद्दिश्य शास्त्रावतरणं कृतम् इति. न हि प्रपश्यामि ममापनुद्यात् यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमामसपत्नवृद्धं राज्यं सुराणामपि चाधिपत्यम्. संजय उवाच एवमुक्त्वा हृषीकेशः गुडाकेशः परन्तपः नयोत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः इति. मूलश्लोकस्य श्लोकद्वयस्य भाष्यस्य च साधारणरूपेण आपाततः अर्थानुसन्धानं कृतम्. इदानीं तात्पर्यचन्द्रिकाम् आलोकयामः. तदत्र श्रीमद्वेदान्तदेशिकाः एवमुक्त्वेति श्लोके हृषीकेशपदेन सदर्थश्रवणाय अर्जुनहृषीकप्रेरकत्वम् यच्छोकमुच्छोषणमिन्द्रियाणाम् इत्याद्युक्त इन्द्रियक्षोभशान्तिकरत्वं च व्यञ्जितम्. हृष्यन्ति हर्षयन्ति इति हृषीकाणि इन्द्रियाणि एवमुक्त्वा स्व अवस्थामावेद्य इत्यर्थः. निद्रालस्ये गुडाका स्यादिति गुडाका निद्रा तस्य ईशः गुडाकेशः प्रबुद्धस्वभाव इत्यर्थः. पिण्डितकेश इति वा. गोविन्दशब्देन शोकापनोदनयोग्यवाक्छादित्वं गोशब्दनिर्दिष्टायाः भुवो भारावतरणार्थप्रवृत्तत्वं च अभिप्रेतम् इति. एतावत्पर्यन्तं तात्पर्यचन्द्रिका अपि अस्माभिः आलोकिता आसीत्. अत्र हृषीकेशशब्दः प्रयुक्तः. हृषीकाणाम् इन्द्रियाणां प्रेरकत्वम् अपेक्षितं सदर्थश्रवणाय. उत्तमानाम् अर्थानां श्रवणार्थं इंद्रियाणां प्रेरणा अनिवार्या. असदर्थानां दुष्टानां च विचाराणां श्रवणार्थम् इंद्रियं प्रेरणया विना एव इंद्रियं प्रवृत्तं भवति. तत्तु वयमपि जानीमः एव. किमपि लौकिकं विषयादिकं भवति चेत् सर्वथा दुष्टविषयादिकं भवति चेत् प्रेरणया विना एव इन्द्रियादिकं प्रवृत्तं भवति. शीघ्रं शृणोति,
यथा कथमपि श्रोत्रेन्द्रियं तत्र प्रवर्त्य तत् वयं शृणुमः, तत्र प्रेरणायाः आवश्यकता एव न भवति। सदर्थं श्रवणम् इति भवति चेत् तदानीम् उत्तम अर्थानां श्रवणार्थं, कथावार्तादीनां श्रवणार्थं, श्रीमद्भागवत सप्ताहादि श्रवणार्थं, कालक्षेपादिकरणार्थं, सद्ग्रन्थानाम् अवलोकनार्थं, मन्दिरादिगमनार्थं, भगवद्दिव्यमङ्गलविग्रहदर्शनार्थम् इन्द्रियादीनां प्रेरणा अपेक्षिता भवति। वस्तुतः सदर्थश्रवणे दर्शने एव इन्द्रियाणां कृते हर्षः आनन्दः। असदर्थश्रवणेन इन्द्रियाणां कृते हर्षः आनन्दः नास्ति, प्रत्युत हर्षः आनन्दः इव भाति। सर्वम् अस्मत् स्वभावानुगुणम्। अस्मत्कृते दुष्टविषयादिकमेव रोचते तर्हि तेषां श्रवणे एव इन्द्रियादिकं हर्षम् अनुभवन्ति इव भाति। वस्तुतः तेन हर्षो नास्ति। अतः स्पष्टयन्ति इन्द्रियम् इति चेत् तस्य कृते तद्वारा हर्षः एव भवेत्, आनन्दः एव भवेत्। हर्षं प्राप्नुवन्ति, हर्षं प्रापयन्ति अपि इन्द्रियाणि। अतः हृष्यन्ति हर्षयन्ति इति वा हृषीकाणि इन्द्रियाणि। अस्मान्नपि मोदयन्ति, अस्मदिन्द्रियद्वारा परानपि मोदयन्ति, मोदमनुभावयन्ति। अतः इन्द्रियाणि हर्षसाधनानि, आनन्दसाधनानि। परन्तु विना प्रयासम् अनानन्दविषयेषु, अहर्षविषयेषु, दुःखविषयेषु प्रवृत्तानि भवन्ति। हर्षविषयेषु प्रवर्तनीयानि आपतन्ति। तत्रापि युद्धक्षेत्रे साक्षात् गीतोपदेशः, तदर्थं तु प्रेरणा तु अपेक्षिता एव भवति। अतः ऋषिकेशकः इन्द्रियाणां सर्वेषां च हर्षप्रापकस्वभावः परमपुरुषः ऋषिकेशः गुडाकेशम् इदम् उवाच। आचार्येऽपि योग्यता भवेत्, उपदेष्टरि, श्रोतरि अपि योग्यता भवेत्। सोऽपि गुडाका निद्रा तं जितवान् भवेत्। अतः आलस्यादिजयम् इति चेत् किमिति चेत् निद्राजयः एव। यः निद्रादिकं जितवान् सः लोके सर्वमपि जेतुं शक्नोति। तदपि अस्माभिः लोके बहुत्र आलोकितमपि। तस्य ईशः अतः सर्वदा प्रबुद्धस्वभावः इत्यर्थः। अहं कालक्षेपादिकं सदर्थश्रवणादिकं करोमि इति कृत्वा कथाप्रस्तावमण्टपं प्रविश्य तत्रापि उपविश्य निद्रामेव करोति चेत् तेन कोऽपि लाभो नास्ति। अतः निद्रा स्वभावः एव जेतव्यः। शीघ्रम् उत्थाय स्नानादिकं विधाय अनुष्ठानादिकं च विधाय कालक्षेपगोष्ठीप्रवेशः मुख्यः नास्ति। प्रवेश अनन्तरं यदर्थं एतत् सर्वं च कृतं तत्तादृशे कालक्षेपे कथावार्तादिश्रवणे सदर्थश्रवणे निरन्तरं प्रबुद्धरूपेण भवेत्, जाग्रतरूपेण भवेत्। प्रत्येकं वाक्यं, प्रत्येकं पदं, प्रत्येकम् अक्षरं च सुस्फुटं श्रुत्वा अवगत्य अग्रे सरेत्।
तदर्थं प्रबोधः अपेक्षितः। विविधविषयचिन्तने मतिः सततं प्रवृत्तं भवेत्। उच्यमानः विषयः एको भवति, परन्तु चिन्त्यमानः विषयः अनेकः अपि भवति। एवं रूपेण प्रबुद्धस्वभावः भवति चेदेव उपदेशात् पूर्णपरिज्ञानं श्रोतुः भवितुमर्हति। अतः श्रोतरि निद्रालस्यादिकं न स्यात्, तादृशः अयम्। एवं पूर्वपरिश्रमादिकमपि अपेक्षितं। विना पूर्वपरिश्रमादिकं सः उपदेश्यमानम् अवगन्तुमपि नार्हति, उपदिश्यमानम् अवगन्तुमपि नार्हति। अतः परन्तपः सः अर्जुनः परन्तपः व्याख्यानद्वयम् उत्तमतपस्वी इत्यर्थः। श्रेष्ठतपस्वी स्वयं कायक्लेशादिकं निखिलमपि कर्तुं समर्थः। एवं ये परं प्रतिपक्षिरूपेण आयान्ति तान् तापयितुमपि समर्थः। परान् तापयति इत्यपि परन्तपः। एवं रूपेण विद्यमानः अयम् अर्जुनः न योत्स्यामि इति गोविन्दमुक्त्वा तूष्णीं बभूवः इति सञ्जयः धृतराष्ट्राय कथयति। तत्र गोविन्दः अपि गोशब्देन निर्दिष्टः। गोविन्दतः गां विन्दते इत्यर्थः। गोशब्देन अत्र भुवः अर्थः, नाम भुवः भारमपि एषः पूर्णरूपेण अवतारयितुं समर्थः। तादृशः अयं गोविन्दः। भूभार अवतरणव्याजेन इत्युक्तं खलु। संसारः भूः इति चेत् भूमिः पृथिवी, तत्र यत् क्लेशादिकं वयम् अनुभवामः तत् क्लेशादिकं क्लेश इव न भवेत्। संसारे भवेत् अन्नपानादिकं स्वीकुर्यात्, व्याध्यादिना अधिकरूपेण पीडितः न भवेत्। व्याध्यादिकं भवति संसारत्वात्, तथापि सुखी स्यात्। पूर्णरूपेण आदिनं धनकनकादिसङ्ग्रहे एव एषः निरन्तरं प्रवर्तमानः भवति, तथापि असुखं तु कुत्रापि न भवेत्। तथा जीवनं यापनीयं चेत् तदानीं परमपुरुषस्य एतस्य विशेष अनुग्रहः एव अपेक्षितो भवति। तदीय उपदेशादिना तदुक्तक्रमेण यदि वयं जीवामः, यदि वयम् अस्माकीनं जीवनं निर्वर्तयामः, तदानीम् अयं संसारः भारवहः न भवति। अतः गोविन्दं मत्वा भुवि जीवेत्, गोविन्दमार्गे भुवि जीवनं कुर्यात्। गोविन्दमुक्त्वा एषः तूष्णीं बभूव। एवं चेत् संसारान्तर्गतयुद्धभारः पूर्णरूपेण अवतारितः भवति। तत्तादृशः अयमुपदेशः। अतः तदर्थं श्रोतुं गीतोपदेशश्रवणे पूर्णरूपेण प्रबुद्धस्वभावः भवति चेदेव लाभाय कल्पते। अन्यथा गीतोपदेशोऽपि कार्याय न भवति।
अस्त्येव खलु गीतोपदेशः लोके सर्वेषां कृते गीतोपदेशः उपयोगाय न कल्पते। ये गोविन्दं मत्वा तस्य धारणादिकं कुर्वन्ति तेषां कृते एव भूभार अवतारिकारूपेण भवति गीता। अन्यथा भूभार अवतरणमपि गीतोपदेशेन न अवाप्तुं शक्यते इत्यभिप्रायेण एव तत्र सञ्जयः गोविन्दमुक्त्वा तूष्णीं बभूव। हे धृतराष्ट्र, गोविन्दमुक्त्वा तूष्णीं बभूव। भूभार अवतारणे यः पठिष्ठः तत्तादृशं श्रीकृष्णम् उक्त्वा तूष्णीं बभूवः हा इति प्रसिद्धौ। तूष्णीम् अभवत् खलु इति चेत् एतस्य समीपे उक्त्वा तत्र शरणागतिं कृत्वा तूष्णीं वर्तते इति चेत् सः अवश्यमेव एतस्य कृते मार्गदर्शनं कृत्वा एनं संसारात् तारयत्येव इति निर्णयार्थकमपि अर्थतत्त्वं धृतराष्ट्राय निवेदयति अयं सञ्जयः। एषः तूष्णीमभवत्, अतः अस्माकं कौरवाणामेव विजयः इति मा चिन्तय। शरणागतिः श्रीकृष्णस्य सविधे अभवत्, तत्सविधे विनिवेद्य तूष्णीमभवत् खलु। अतः कथमपि स्वोपदेशेन एनं युद्धाय उत्थापयत्येव, योजयत्येव, युद्धं तु भविष्यत्येव, तत्र भवदीयाः पराजिताश्च भवन्त्येव इत्याकारकमपि अर्थतत्त्वं पूर्वमेव आवेदयतीव भाति। एवमनेन उपोद्घातेन उचितावसरे वक्ष्यमाणशास्त्रावतरणसङ्गतिं वदन् अर्थादुपोद्घातसङ्ग्रहश्लोकं च व्याकरोति एवम् इति। उपोद्घातेन उचितावसरे गीतायाः कृते उपदेशस्य कृते उपोद्घातः, पूर्वं तत्कृते पृष्ठभूमिनिर्माणादिकं कर्तव्यम्। उपदेशादिकम् एवमेव न कर्तव्यं। पूर्वपीठिका उपदेशादीनां कृते अपेक्षिता एव भवति। कदाचित् वयमपि वदामः खलु, यस्य कस्यापि विषये कंप्लेंट इत्यादिकम् आगच्छति चेत् समाधानं यच्छामः। भवान् तूष्णीं भव, अहं समये आगते तत्कृते एतत् सर्वमपि विनिवेदयामि। नाम कोऽर्थः, यदा सुसमयः आयाति, अवतारिका आयाति, उपोद्घातः सम्यक् पृष्ठभूमिः विनिर्मिता भवति, तदानीं तत्कृते अहं वक्ष्यामि। नाम तदानीं कार्याय कल्पते। नाम सः श्रोतुं समर्थो भूत्वा स्वीकृत्य अस्माकीनं कार्यं कर्तुम् अर्हति। अतः सर्वत्रापि पीठिका आरचनं तु अनिवार्यरूपेण अपेक्षितमेव भवति। अत्रापि अध्यात्मशास्त्र उपदेशाय पीठिका रूपेण उपोद्घातरूपेण वक्ष्यमाणशास्त्र अवतरणसङ्गतिम् अध्यात्मशास्त्ररूप गीतोपदेशः तस्य अवतरणसङ्गतिं च इदानीं वदन्। संगतिः प्रसंगात् अध्यात्मशास्त्रम् एतस्य कृते
उपदेष्टव्यमेव, अतः आरम्भः क्रियते। यतोहि सः शाधिमां त्वां प्रपन्नम् इत्येवं रूपेण शरणागतिमकरोत्। यच्छ्रेयः निश्चितं ब्रूहि तन्मे, अहं तव शिष्यः, अहम अन्यस्य कस्यापि आश्रयणं न अकरवम् त्वां विना, अतः त्वमेव मत्कृते मार्गदर्शनं यदि कर्तुमर्हति तदानीमेव अवगन्तुं शक्नोमि इति स्फुटरूपेण एषः एतस्य उपदेशस्य कृते संगतिं वदन् उपोद्घातसंग्रहश्लोकं न हि प्रपश्यामि इत्यादिना एव उक्त्वा हृषीकेशम् इत्यादिना च उपोद्घातसंग्रहश्लोकं च व्याकरोति, तस्य व्याख्यानं करोति। एवमुक्त्वा इत्यादिरूपेण विद्यमानः संग्रहश्लोकः उपोद्घातस्य कृते अवतारिकारूपेण एषः तूष्णीं बभूव मौनम् आवृत्य, नाम मौनेन भवेत् श्रोता, स्वकीयम् अभिप्रायं स्फुटरूपेण विनिवेद्य भवानेव एतस्य कृते समाधानं कर्तुमर्हति इति विनिश्चित्य च तूष्णीं भवति। तदनन्तरमेव सः उपदेष्टा उपदेशस्य आरम्भं कर्तुं शक्नोति। अतः स्पष्टयति उपोद्घातसंग्रहश्लोकः यो वर्तते एवमुक्त्वा इत्यादिना तस्य श्लोकस्य व्याख्यानं च करोति एवमस्थाने इत्यादिना। समुपस्थितस्नेहकारुण्याभ्याम् अप्रकृतिं गतं हृषीकेशं गुडाकेशः परन्तपः। अस्थानशब्दस्य अस्थानस्नेहकारुण्यधर्माधर्मधिया कुलम् इति परमाचार्यैः उक्तं खलु, यामुनाचार्यैः। तत्सर्वं कस्य आधारेण इति चेत् एतस्य वचनस्य आधारेण। एवमुक्त्वा हृषीकेशं गुडाकेशः परन्तपः नयोत्स्ये इति गोविन्दमुक्त्वा तूष्णीं बभूव। तत्सविधे नयोत्स्ये इति वदति इति चेत् तदपि क्षत्रियः, वीराधिवीरः, सर्वसमर्थः, परन्तपः, गुडाकेशः अपि तादृशः अयं नयोत्स्ये इति वक्ति इति चेत् तत्र अन्तर्निहितं किमपि मुख्यं कारणं भवेत्। तदपि इन्द्रियाण्यपि कार्यं कर्तुं न समर्थानि, कर्मेन्द्रियाण्यपि न। गाण्डीवमेव अहं गृहीतुं न शक्नोमि, तथा वर्तते स्थितिः। तदानीं तु विना उपदेशेन एतत् शक्यमेव न। तदपि युद्धं, संसारसागरतारकं युद्धं, त्रैलोक्यविजयप्रापकं युद्धम्। एतादृशयुद्धे एतस्य प्रवेशः भवेत् इति चेत् तदर्थं तु उत्तमोत्तमं तत्तादृशं तु प्रेरणाबीजम् अपेक्षितमेव। अन्यथा इदानीमपि एतादृशी एव स्थितिः खलु। किमर्थं मया एतावत् परिश्रमादिकं कर्तव्यं मास्तु इति कृत्वा उत्तमाः प्रामाणिकाः योग्याः प्रजाप्रभुरूपेण विद्यमानाः तूष्णीं भवन्ति चेत्
भारतस्य अद्यावधि 70 वर्षपर्यन्तं या स्थितिरासीत् सा एव स्थितिः अनुवर्तिता भविष्यति। तेषां सर्वेषां कृते अपि ये परम् इदानीं प्रबुद्धस्वभावाः सन्तः पूर्णरूपेण स्वां समर्प्य भारतस्य कृते योगक्षेमादिकं भवेदिति विचिन्त्य प्रवृत्ताः वर्तन्ते, तेषां कृतेपि एषा भगवद्गीता एव प्रेरणास्रोतरूपेण विद्यमाना। श्रीमन्महाभारत भारतादिकमपि निखिलं रामायणादिकं निखिलमपि प्रेरणास्रोतोरूपेण विद्यमानम्। अतः एव खलु भारतीयाः एवं रूपेण प्रवृत्ताः भवितुमर्हन्ति। तत्तादृश उपदेशः केवलम् अर्जुनस्य कृते एव उपयोगाय भवेदिति न अयम् उपदेशः। ये परम् अर्जुन स्थाने तदवसरे तदवस्थायां भवन्ति तेषां सर्वेषां कृते स्वस्वजीवने तत्तत् स्तरे तत् सर्वेषां कृते उपयोगाय भवेत्। तथा अयं परमपुरुषः परमकारुणिकः करुणामूर्तिः पार्थः उपदिदेशः। अतः एव वदति त्रैलोक्यविजयं युज्यते एतद्युद्धेन त्रिलोकस्यापि विजयः, त्रिलोकस्यापि सर्वदा विजयः। यदा यदा अस्य अवलम्बनं ये कुर्वन्ति तेषां सर्वेषां कृते सार्वकालिकरूपेण युद्धप्रोत्साहकस्थानरूपेण स्वकार्यप्रवर्तककारणरूपेण स्रोतोरूपेण विद्यमानः अयमुपदेशः। अतः त्रैलोक्यविजयप्रापकरूपेण विद्यमानः अयमुपदेशः। तत्कदा भवति इति चेत् अस्थाने स्नेहकारुण्यादिकं जागृतं भवति चेदेव एतत् भवितुमर्हति। विषमे समुपस्थितम् इत्येतद्विषयत्वं व्यञ्जयन्। विषमे समुपस्थितं पूर्वं गीतायाम् आगतमेव वाक्यम्। एषः विषमे समुपस्थितः, समेन उपस्थितः विषमे। यत्र स्नेहः न भवेत् तत्र स्नेहः, यत्र कारुण्यं न भवेत् तत्र कारुण्यम्। अतः अस्थाने स्नेहकारुण्यं विषमे समुपस्थितम् इत्यादि वचनानुगुणं तद्व्यञ्जयन्। तत्र कारणं किं? स्नेहः कारुण्यम्। अस्थाने स्नेहः कारुण्यं। स्नेहकारुण्याभ्याम् एव अन्वयाय तयोः पृथक् निर्देशं कृतवान्। स्नेहकारुण्याभ्याम् अप्रकृतिङ्गतम् अस्वभावङ्गतम्। स्वस्य यः स्वभावः तस्मात् विरुद्धस्वभावः भवति। स्वस्य स्वभावः क्षत्रियस्य युद्धं, धर्मयुद्धं। धर्मयुद्धम् इत्यपि सः जानाति, तथापि तस्मात् अधर्मस्य अभिभवो भवति खलु इति संशयः जागृतः। अतः स्वस्वभावात् विरुद्धस्वभावः भवति। सर्वथा विरुद्धस्वभावः। कथमपि अहं युद्धं कर्तुमेव न पारयामि, न योत्स्ये इति स्फुटं स्वीयम् अप्राकृतिकं स्वभावं विनिवेद्य, कृष्णाय विनिवेद्य तूष्णीमभवत् तत्रान्वयः। तयोः द्वयोः अपि स्नेहकारुण्ययोः पृथक् निर्देशः कृतः। अप्रकृतिङ्गतम् आकुलशब्दार्थः अप्रकृतिङ्गतम् आकुलितः इत्यायाति मूले।
अतः स्नेह कारुण्यापि आकुलं पार्थं प्रपन्नमुद्दिश्य समन्तात् मनः कलुषितं भवति, कालुष्यपूर्णं भवति, समन्तात् कालुष्यं प्राप्नोति। स्नेहेन कारुण्येन च करुणया च स्नेहेन वस्तुतः स्नेहः कारुण्यम् एतदुभयमपि गुणः, स्थाने गुणः अस्थाने तु दोषः। अस्थाने दोषः दोषरूपत्वं प्राप्तः, अतः अयम् अस्वभावङ्गतः। तेन स्वभावतः स्वभावतः यत् धीरत्वमासीत् तदिदानीम् अपगतं, नाम अधीरत्वमागतं। धिया रममाणः आसीत्, इदानीं धिया रममाणः नाभवत्। बुद्ध्या युद्धक्षेत्रे सम्यक् क्रीडति चेदेव खलु सः जयं प्राप्तुं शक्नोति। इदानीं बुद्धिः अपि कार्यमेव न करोति, कार्यं कर्तुं प्रवृत्तापि न भवति बुद्धिः, अधीरत्वं गतः। अतः अधीरत्वं धीरत्वम् अत्र स्वभावतः सूच्यते, स्वभावः सूच्यते। यत् अधीरत्वं गतः इत्यर्थः अप्रकृतिं गतः इति चेत् अपहतस्वभावः इति स्वेनैव उक्तम्। सप्तमश्लोकव्याख्यानाय व्याख्याने यत् अपहतस्वभावः इत्युक्तम्। स्वकीयः स्वभावः यो वर्तते सः पूर्णरूपेण अपहतः अभवत्, अपगतः इत्यर्थः। अपहतस्वभावः एतेन कार्पण्यदोषोपहतस्वभावत्वं धर्मसम्मूढचेतस्त्वे हेतुतया उक्तमित्यपि दर्शितम्। कार्पण्यदोषोपहतस्वभावः कृपणता तत्तादृशदोषेण स्वकीयः स्वभावः धीरत्वरूपः स्वभावः घातितः अपहतः। तदानीं धीरत्वस्य कृते घातः भवति, क्षतिः भवति। धीरत्वं क्षतिग्रस्तं भवति इति चेत् अधीरत्वं प्राप्नोति इत्यर्थः। कारणं किम्? मनः मोहितमभूत्। धर्मसम्मूढं चेतः, धर्मसम्मूढचेताः इत्येवं रूपेण मूलं वाक्यं पूर्वं श्रुतमपि, अतः तदाधारेण अत्र दर्शयति। मूल पश्यतु तत्र धर्मसम्मूढचेतस्त्वे हेतुतया उक्तमित्यपि दर्शितम्। धर्मसम्मूढचेताः इत्येतद्विवरणरूपेण अत्र धर्माधर्मधिया कुलम्। धर्माधर्मधिया इत्यस्यापि अर्थः क्षत्रियाणामित्यादिना उक्तः। क्षत्रियाणां युद्धं परमधर्ममपि अधर्मं मन्वानम्। धर्माधर्मधिया कुलम् आकुलम्। धर्मः अधर्मः इति अनयोः द्वयोः विषये बुद्धिः एव भ्रमिता अभवत्, भ्रमयुक्ता अभवत्। किमयं धर्मः उत अधर्मः
किं युद्धः धर्मः इदानीम् उत अधर्मः इत्येवं रूपेण तद्विषये तत्कृते मोहः अभवत्। अतः धर्माधर्मधिया इत्यस्यैव व्याख्यानमत्र क्षत्रियाणां युद्धं परमधर्मः तं परमधर्मम् अपि अधर्मम् इति मन्वानम्। तदेव कारणं धर्मसम्मूढचेताः इत्येवं रूपेण मनसि एव धर्मविषये मोहः तदानीमेव भवति खलु। यदा मोहः अभवत् धर्मविषये मूढबुद्धिः जागृता, भ्रान्तिः अभवत्, किम् अयं धर्मः उत अधर्मः इत्येवं रूपेण संशयः अपि जागृतः अभवत्। तदानीं तयोर्मध्ये कः धर्मः इति बोद्धुम् इच्छया धर्म बुभुत्सया एषः शरणागतः अर्जुनः। शरणागतं येनम् अर्जुनम् उद्दिश्य इत्यर्थः, पार्थम् उद्दिश्य इत्यर्थः। धर्मे अपि अधर्मधीः धर्माधर्मधीः कीदृशी स्थितिः इति चेत् यथा भ्रमः लोके शुक्तिरजतादिविषये भवति तथा धर्मे अधर्मबुद्धिः अधर्मे धर्मबुद्धिः। युद्धं न कर्तव्यम् इत्येतस्मिन् विषये एव धर्मबुद्धिः, युद्धं कर्तव्यम् इत्येतस्मिन् विषये अधर्मबुद्धिः। अतः धर्माधर्मधिया कुलम् इत्यर्थः। भ्रमः एव जागृतः। कथं भ्रमः इति चेत् शुक्तिरजतादिभ्रमवत् तत्सर्वथा विरुद्धरूपेण अभूत्। शुक्तिविषये रजतबुद्धिः रजतविषये शुक्तिबुद्धिः यथा सर्वथा भ्रमरूपा भवति विरुद्धरूपा भवति तथा एवं धर्माधर्मविषये एतत्कृते मोहेन चेतसि समुत्पन्न मोहेन भ्रान्तिः अभवत्। शुक्तिरजत धीः इतिवत् शुक्तिरजत धीरितिवत् तद्वत् इत्यर्थः। तत्र यथार्थक्यादिपक्षे भेदाग्रहो विवक्षितः। शुक्तिरजत धीः इति भवति खलु। शुक्तौ रजतज्ञानं रजते शुक्तिज्ञानं। शुक्तौ यद्वर्तते रजते यद्वर्तते रजतत्वं तस्य अग्रहणादित्यर्थः। तत् अख्याति न ख्यायते इति। इदानीम् एवं नास्ति। शुक्तौ रजतगत अंशस्यैव ग्रहणं भवति। किं फाळफल्यादिकं रजते शुक्तिगत फाळफल्यस्य दर्शनेन इदं रजतम् इति वक्ति। तर्हि फाळफल्यं शुक्तौ नास्ति वा इति चेत् अस्ति। सः कस्य धर्मः इति चेत् रजतस्य धर्मः। रजतस्य फाळफल्यरूपधर्मस्य शुक्तौ विद्यमानत्वादेव शुक्तौ भ्रमः भवति। न हि अस्मत्कृते कृष्णवर्णीय लोहे रजतभ्रमः भवति, प्रत्युत श्वेतवर्णीयलोहे एव अस्मत्कृते रजतभ्रमः भवति। श्वेतवर्णविशिष्टे एव भवति।
श्वेतवर्णोऽस्ति इति कृत्वा चन्द्रमायां रजतभ्रमः न भवति, परन्तु शुक्तौ रजते विद्यमानफालफल्यधर्मः यो वर्तते तस्य ग्रहणेन भवति। अतः तत् फालफल्यं रजते विद्यमानः एव धर्मः। अतः विद्यमानस्यैव भानं यथार्थस्यैव भानं ख्यातिः नाम ख्यायते प्रतीयते। प्रतीतिः कथं भवति? अस्ति चेत् खलु भवति। अतः विद्यमानस्यैव भ्रमः इति विद्यमानत्वात् सः धर्मः तत्र अस्ति इत्यर्थः। अतः यथार्थख्यातिः एव तत्र विवक्षिता। तत्र यथार्थख्यातिपक्षे भेद अग्रहः विवक्षितः। यथा यो वर्तते तस्यैव ख्यातिः, परन्तु रजतस्य फालफल्यं शुक्तिकायाः फालफल्यम् इति उभयोर्मध्ये फालफल्ये भेदोऽस्ति, स च भेदः न गृहीतः। अतः शुक्तौ रजतभ्रमः भवति। यो धर्मः तत्र यो धर्मः तत्र अधर्मबुद्धि, यः अधर्मः तत्र धर्मबुद्धि। कथं भवति चेत् भेद अग्रहात् भवति। भेदः न गृहीतः। एतेषु कौरवेषु दौष्ट्यं न गृहीतम् अनेन। स्नेहात् कारुण्यात् आत्मीयत्वबुद्धिः आगता। बन्धुस्नेहात् बन्धुविषयककारुण्यात् अधर्मः विद्यमानः अपि न गृहीतः। अतः अभेद अग्रहः तत्र कारणम् इत्यर्थः। यथार्थख्यातिपक्षे अपि अभेद अग्रहः तन्मूलभूतभ्रमस्य कृते कारणं भवति। यथा लोके मूलभूतभ्रमस्य कृते अभेद अग्रहः कारणं, तथा अत्रापि अभेद अग्रहः कारणम्। एते बन्धवः एव खलु, स्नेहः भवेदेव खलु, कारुण्यमपि भवेदेव खलु, अन्यथा बन्धवः बान्धवाः इत्येवं रूपेण न भवति खलु। तथापि एते केवलं व्यपदेशमात्रबन्धवः इत्याकारकः अंशः न गृहीतः। भेदः सामान्यबन्धुषु एतेषु च विद्यमानः भेदः अनेन अर्जुनेन न गृहीतः। अतः भ्रमः आगतः। एतादृशभेदः यदा वयं परिचाययामः तदानीं सः भ्रमः अपगतो भवति। तदर्थं किं कर्तव्यम्? एते व्यपदेशमात्रबन्धवः इत्याकारकः अंशः सर्वप्रथमं तत्कृते बोधनीयम्। बान्धवाः इत्युक्त्वा व्यपदेशमात्रत्वं कथं भवति? बान्धवाः चेत् बान्धवाः एव ಏನ ಸರಿ ಅದಕ್ಕೆ
இது நேபாளமே என்கிட்டே இருந்தது. உண்டா எந்தா தெரியல. ஒருத்தியோ அதுக்கு என்ன எனக்கு உண்டு என் மனசில் நேதி கொடுக்கணுந்து. சரி ஆட்டம் ஆட்டம் பரவாயில்ல. धर्माधर्मधियाकुलम् पश्यतु अत्र तामसी च इयं धीः अधर्मं धर्ममिति या मन्यते. अष्टादशे अध्याये पुनः उपपादयति. धर्मे अधर्मबुद्धिः अधर्मे धर्मबुद्धिः आयाति चेत् भ्रमः आयाति चेत् तस्य मूलं किमिति चेत् तमः. गुणाः त्रयः वर्तन्ते. सत्त्वगुणमस्ति चेदेव यथार्थज्ञानं भवितुमर्हति. रजोगुणः अथवा तमोगुणो भवति चेत् अन्यान्यप्रतीतिः सर्वथा भेदप्रतीतिः भेदप्रतीतिः भवति, विरुद्धप्रतीतिः भवति. अतः तमोगुण आवरणं त्वयि न भवेत्. भवान् सात्विकः भवेत्, तामसिकः न भवेत्. तामसिकः भवति चेदेव एतादृश भ्रान्तेः अवसरः. अतः स्पष्टयति अग्रे. अतः स्मारयन्ति तामसी चेयं धीः इयं धीः तामसी धीः. कथम् अग्रे वक्ष्यते पश्यन्तु. अधर्मं धर्ममिति या मन्यते तामसावृताः. तमसावृताः तमसा आवृताः एव अधर्मं धर्मं धर्मम् अधर्मम् इत्येवं रूपेण मन्यते. अत्र अस्थानस्नेहकारुण्यकारणेन जातः भ्रमविशेषः. अधर्मे धर्ममिति धर्मे अधर्ममिति. अस्थानस्नेहकारुण्याभ्यां जाता धर्माधर्मधीः इति विग्रहो द्रष्टव्यः. विग्रहो द्रष्टव्यः. स्नेहकारुण्यधर्माधर्मभयाकुलेत्यादि प्राचीनभाष्यानुसारेण धर्माधर्मभयाकुलमिति पाठेतु त्रयाणां धर्मः द्वन्द्वः. धर्माधर्मधियाकुलम्. आकुलं तत्र प्रधानं भ्रान्तम् इत्यर्थः. अत्र अस्थानस्नेहकारुण्याभ्यां धर्माधर्मधियाकुलम्. स्नेहकारुण्याभ्यां जाता धर्माधर्मधिः. तदानीं धर्माधर्मभयाकुलम् इति पाठे धर्माधर्मधया भयः धर्माधर्मभीतिः इत्यर्थः. अतः एषः मोहशान्त्यर्थं. मोहः समुत्पन्नः इति ज्ञायते चेदेव मोहशान्त्यर्थं प्रश्नकरणं शक्यम्. अतः स्पष्टयति पृच्छामि त्वाम् इत्यादि समभिव्याहृतप्रपन्नशब्दार्थः
धर्मबुभुत्सया शरणागतमित्युक्तः एवं यद् धर्मबुभुत्सया धर्म बोद्धुम् इच्छया एषः शरणागतः शरणवरणं गतः इत्यर्थः इति तदग्रे अग्रिमे वर्गे आलोकयामः पार्थमुद्दिश्य इत्यादि वाक्यस्य भाष्यम् श्रीमते रामानुजाय नमः முடிந்தது பாராயணம் பண்ணிடுவோம்.